वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रे शमोद्यन्दुहानाधेनुर्वागस्मानुपसुष्टुतैतु ओं शान्तिः शान्तिः शान्तिः। अहं महामहोपाध्यायः शास्त्रभास्करः आचार्यः कोराडसुब्रह्मण्यः। अद्य तावत् मया पाणिनिना स्वव्याकरणशास्त्रं कथं वा निर्मितं, तत्र का वा युक्तयः सन्ति, तासां युक्तीनाम् उपयोगः अन्यत्र भवति वा इति विषयमधिकृत्य यत्किञ्चित् प्रस्तूयते। तत्र पाणिनिना अष्टाध्यायी विरचिता सूत्राणां विशिष्य व्याकरणसूत्राणां कृते। तत्र किं भवति, सूत्राणि कथं वा, सूत्रशब्दस्य निर्वचनं किम्? अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यञ्च सूत्रं सूत्रविदो विदुः। अस्तोभम् अनवद्यञ्च वाक्यं सूत्रविदो विदुः इत्यर्थः। वाक्यशब्दः अत्र अन्वयार्थम् अध्याह्रियते। तदा एतादृशानि सूत्राणि वर्तन्ते। तत्र सूत्राणां षड्विधत्वं वर्तते। अर्थात् षड्विधसूत्राणि अस्माभिः अष्टाध्याय्यां द्रष्टुं शक्यते। संज्ञा च परिभाषा च विधिर्नियम एव च अधिकारः अधिकारसूत्रम् अतिदेशश्च अधिकारोऽतिदेशश्च षड्विधं सूत्रलक्षणम् इति। विधिसूत्रं तत्र वर्तते। लोके द्वैविध्यमेव वाक्यानां सर्वेषामपि सर्वास्वपि भाषासु विधिर्वा भवतु नियमो वा भवतु, निषेधो वा भवतु, विधिर्वा निषेधो वा। तत्र काश्चन जनैः निषेधविधिः इत्यप्युच्यते। यत्किञ्चिदपि स्यात् विधिर्वा निषेधो वा इति वाक्यस्य द्वैविध्यं। तत्र एवम् उक्ते कानिचन वाक्यानि वेदे लोके च प्रदृश्यमानानि स्तुतिविषयकानि सन्ति, कानिचन वाक्यानि निन्दाविषयकान्यपि वर्तन्ते। तेषामेव अर्थवादाः इति संज्ञा पूर्वमीमांसायां। यत्र सर्वस्यापि वेदाक्षरस्य अध्ययनरूपेण आवश्यकत्वे अत्र अर्थवादैः न विधिरुच्यते न वा निषेधः, तर्हि तेषाम् अनर्थक्यं भवति। तस्मात् जैमिनिना पूर्वमीमांसादर्शने उक्तं यत् अर्थवादानां विधिना सह एकवाक्यता भवति। एकवाक्यता नाम एकार्थबोधकत्वम्। एवमेव निन्दार्थवादानामपि निन्दार्थवादानामपि स्तुतावेव तावत् तात्पर्यं। तर्हि स्तुत्यर्थवादाः विधिवाक्येन सह वाक्यैकवाक्यतां प्राप्य महावाक्यं सम्पद्य ततः अर्थबोधकत्वं जायते इति नियमः। विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति जैमिनिसूत्रेण विधिवाक्येन सह इतरेषाम् अर्थवादरूपाणां वाक्यानां वाक्यैकवाक्यतया एकवाक्यत्वं भवति, तदा महावाक्यं सम्पद्यते। तर्हि निन्दावाक्यानां का गतिः इति प्रश्नः। किमिति चेत् जैमिनिना निन्दावाक्यानां विषये किमपि नोक्तं कण्ठरवेण। तदा शबरस्वामी वक्ति तत्र
न हि निन्दान्यायः कश्चन वर्तते, नियमस्य न्यायस्य शरीरं च एवं भवति। न हि निन्दा निन्द्यन् निन्दितुं प्रवर्तते, किं तर्हि निन्दितात् इतरत् प्रशंसितं, तत्र न निन्दितस्य निन्दा गम्यते किन्तु इतरस्य विधिः इति। तस्मात् यदा रामायणे वेदरूपे रामस्य स्तुतिः चेत् अस्तु नाम न कश्चन प्रमादः, किन्तु यदा रावणनिन्दा तत्र वर्तते, रावणनिन्दापठनेन जनानां रावणं विरुद्ध्य द्वेषः भवति, वेदाध्ययनेन द्वेषः भवति इति कथं वा? तस्मात् शबरस्वामिना एतदुच्यते, तत्र निन्दावाक्यैः निन्दार्थवादैः अथवा निन्दितस्य रावणादिकस्य दुर्योधनादिकस्य न निन्दा प्रवर्तते, किं तर्हि इतरस्य विधिः। रामायणे रावणनिन्दायाः तात्पर्यं तु रामस्तुतौ एव। एवमेव महाभारते दुर्योधनादीनां निन्दानां तात्पर्यं धर्मराजादीनां स्तुतावेव इति निश्चयः। एवं सति अन्यत्र पाणिनीये विधिशास्त्रेण सह संज्ञा परिभाषा अधिकार अतिदेश इति सूत्राणां तावत् अधिकारसूत्राणां परस्परम् अंगांगिभावेन वाक्यैकवाक्यता भवति, तदा महावाक्यं सम्पद्यते। तथैव तत्र शास्त्रप्रवृत्तिः भवति, पदानां संस्कारश्च संजायते इति नियमः। कोऽयम् अंगांगीभावः इति प्रश्नः। पूर्वमीमांसायां दर्शपूर्णमासाभ्यां सर्गकामो यजेत इति वाक्यं स्वीकृत्य तत्र तस्य अंगिवाक्यत्वेन स्वीकरणम् अकारि। ततश्च तत्र आकांक्षा भवति। का वा आकांक्षा? दर्शपूर्णमासाभ्यां सर्गकामः कथं यजेत, कथंकाराकांक्षा। तर्हि तत्रैव अन्यानि वाक्यानि सन्ति, तेषां प्रयाजाः इति नाम। प्रयाजानि यायौ यज्ञाङ्गे इति पाणिनिः। इडो यजति, समिधो यजति, तनूनपातं यजति इत्यादि वाक्यानि प्रयाजरूपाणि तत्र वर्तन्ते। तेषु तु एतेषाम् इट् तनूनपाद्यङ्गानां किं वा प्रयोजनम् अनुष्ठाने इति प्रश्ने अर्थात् फलाकांक्षा भवति। तत्र इतिकर्तव्यताकांक्षा भवति। दर्शपूर्णमासाभ्यां सर्गकामो यजेत इति अंगिवाक्ये। अंगिवाक्येषु इडो यजति इत्यादिषु फलाकांक्षा भवति। किम् एतादृशानाम् इट् समित् तनूनपाद्यङ्गानाम् आचरणे अनुष्ठाने प्रयोजनं किं, फलं किम् इति फलाकांक्षा वर्तते। उभयाकांक्षारूपं प्रकरणं च न साक्षात् विनियोजकं, किन्तु महावाक्यकल्पनद्वारा। तथा च अंगांगिभावः अत्र वर्तते इति कृत्वा अंगिवाक्यं दर्शपूर्णमासाभ्याम् इत्यादि अंगवाक्यानि च इडो यजति, तनूनपाद्यजति इत्यादीनि। अंगांगिभावेन अंगांगिभावः महावाक्यनिर्माणे कश्चन उपायः। मीमांसकैः उपकार्योपकारकभावः, गुणगुणिभावः, अंगांगिभावः, शेषशेषिभावः इत्याद्युपायाः तावत् स्वीकृताः। सर्वेषामपि एतेषां विशेषणविशेष्यभावे तात्पर्यम् अन्वयः। तर्हि अत्र अंगांगिभावेन इट् तनूनपाद्यङ्गसहिताभ्यां दर्शपूर्णमासाभ्यां सर्गकामो यजेत इति महावाक्यं सम्पद्यते। अमुमेव पन्थानं स्वीकृत्य पाणिनिनापि स्वशास्त्रे विधिशास्त्रं वर्तते। उदाहरणं स्वीकुर्मः, वृद्धिरेचि इति विधिशास्त्रं। तत्र
संज्ञापरिभाषाधिकारात् सूत्राणि आगच्छन्ति। आद्गुणः इत्यतः आत् इति अनुवृत्तिरपि भवति। अधिकारः एकः पूर्वपरयोः इति अधिकारसूत्रं वर्तते। वृद्धिशब्दस्य ज्ञानार्थं वृद्धिरादैच् इति संज्ञासूत्रं च आगच्छति। एवमेव तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मात् इति उत्तरस्य इति परिभाषाद्वयम् अत्र आगच्छति। सम्मेलनेन च आत् एचि परे एकः वृद्धिः एकादेशः स्यात् इति सम्पूर्णं महावाक्यं सिद्ध्यति। तेनैव अष्टैश्वर्यम् इत्यादि उदाहरणेषु सन्धिसंस्कारः भवति। तस्मात् महावाक्येनैव सर्वत्र व्याकरणे तेषां संस्कारः भवति इति अयं कश्चन विषयः। अन्यत्र च अधिकारसूत्रस्य को अर्थः? अधिकः कारः अधिकारः इति महाभाष्ये उक्तं। स्वस्थरे वाक्यार्थबोधाजनकत्वे सति स्वोत्तरवर्तिविधिशास्त्रैकतापन्नत्वम् अधिकारत्वम् इति नयः। तत्र यत्र अधिकारसूत्रम् उच्चारितं तत्र तस्य सूत्रस्य यः कञ्चन अर्थः भवति न तु सम्पूर्णार्थः। एकः पूर्वपरयोः इत्यादीनि उदाहरणानि। एवमेव परिभाषा इत्यस्य च अधिकारस्य किञ्चन सूत्रपर्यन्तं गच्छति। परिभाषा तु एवं नैव। सर्वत्रापि शास्त्रेषु ऊर्ध्वम् अधः पुरतः पश्चाद्वा गच्छति परिभाषा। परितो व्यापृतां भाषां परिभाषां प्रचक्षते इति नियमः तत्र। अस्तु, अन्यत्र अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इति प्रातिपदिकसंज्ञा विहिता पाणिनिना। अत्र अर्थशब्दस्य को वा अर्थः? अर्थशब्दस्य द्वावर्थौ भवतः। बौद्धार्थः एकः, बाह्यार्थः अन्यः। घटं कुरु इति वाक्ये बुद्धिस्थं घटं बाह्यस्थं कुरु इत्येव अर्थः। कस्मादिति चेत् सर्वस्यापि पदार्थस्य अत्र आनयनं प्रत्यक्षतया दर्शनं स्पर्शनार्हं वा न वा इति तत्र निरूपणीयं वर्तते। एतत् सर्वमपि न घटते, असम्भवः। तस्मात् विशिष्य मृगतृष्णा, वन्ध्यापुत्रः इत्यादीनां शब्दानां तत्र बाह्यार्थः न भवति। अत्यन्तासत्यभिह्यर्थे ज्ञानं शब्दः करोति इति प्रत्यक्षसूत्रे श्लोकवार्तिके कुमारिलः प्राह। तदेव वाक्यं खण्डनखण्डकाद्येपि स्वीकृतं श्रीहर्षेण। अत्र केचन शब्दाः सन्ति येषाम् अर्थः न बाह्यस्थः, किन्तु मनसि तु तस्य अर्थः भासते, अर्थात् बौद्धार्थः भासते। यथा मृगतृष्णः अथवा वन्ध्यापुत्रः। वन्ध्या अस्ति, पुत्रः अस्ति, न तु वन्ध्यापुत्रः वन्ध्यायाः जातः यः पुत्रः इति चेत् तत्र नास्ति। किन्तु अयं वन्ध्यापुत्रः किमपि कार्यं न करोति, निष्फलम् एव समयं तावत् यापयति इत्यादिप्रयोगेषु वन्ध्यापुत्रशब्दस्य निरर्थकमस्य जीवनम् अयञ्च व्यर्थ एव इत्याद्यर्थः स्फुरति मनसि। तत्र वन्ध्या भवति, पुत्रोपि भवति, न वन्ध्यापुत्रः। एवमेव गगनं भवति, कुसुममपि भवति, न गगनकुसुमं। तस्मात् एतादृशेषु विषयेषु किं करणीयमिति स्मृत्वा तत्र पाणिनेः व्याकरणे सर्वत्र बौद्धार्थ एव स्वीकृतः, न तु बाह्यार्थः। तस्मात् मृगतृष्णा, वन्ध्यापुत्रः इत्यादीनां शब्दानां बाह्यार्थस्य अभावेपि बौद्धार्थस्य सत्वात्
बौद्धार्थमेव मनसि कृत्य प्रातिपदिकत्वं वर्तते। प्रातिपदिकत्वे तु विभक्तयः भवन्ति, सु और्जस् इत्यादयः। द्व्याकयोर्द्विवचनैकवचने बहुषु बहुवचनं विभक्तिः कर्तरिकृतौ कारकाण्यपि भवन्ति, कर्मणि द्वितीया कर्तृगणयोस्तृतीया इत्यादिरूपेण। तस्मात् पाणिनिना अत्र शास्त्रे प्रातिपदिकं नाम बौद्धार्थसहितम् इत्येव। बाह्यार्थः भवतु मा वा भूत्, न काचन क्षतिः इत्युक्तम्। एवमेव पाणिनिना यद्यपि वर्णमारभ्य महावाक्यपर्यन्तं तावत् शब्दसंस्कारः कृतः, शब्दशब्दः भाषान्तरीकरणम् अनुवादं न सहते, यस्मात् शब्दशब्दस्य बहवः अर्थाः सन्ति। वर्णः, प्रकृतिः, प्रत्ययः, पदं, वाक्यम्, अवान्तरवाक्यं, महावाक्यं, परा पश्यन्ती मध्यमा वैखरी, शब्दप्रमाणं, ध्वनिः इत्यादयः। तस्मात् तु शब्दशब्द एव तत्र सर्वैरपि प्रयोक्तव्यः। अत्र शब्दविषये यद्यपि कारक सुप्तिङ्गन्तं पदमिति पदशास्त्रमित्युच्यते, पदमेव प्राधान्येन तत्र संस्क्रियते इति कृत्वा प्राधान्येन व्यपदेशाः भवन्ति इति नियमानुसारम् अस्माभिः पदशास्त्रम् इत्युच्यते। एवमेव वाक्यशास्त्रं, प्रमाणशास्त्रम् इत्यपि। तत्र पाणिनिना न केवलं पदानि संस्कृतानि, अपितु वाक्यमपि संस्कृतं कारकप्रक्रिया साहाय्येन। तदस्य तत्र कर्तृकारकं, कर्मकारकं, करणकारकं, सम्प्रदानकारकम्, अपादानकारकम्, अधिकरणकारकम् इति 6 कारकाणि भवन्ति। कारकं नाम क्रियाजनकत्वं कारकत्वं। चैत्रः इत्युक्ते किं करोति चैत्रः इति क्रियायाः आकाङ्क्षा तत्र भवति। पचति इत्युक्ते चैत्रः पचति इति परस्परं साकाङ्क्षत्वात् एकं वाक्यं साकाङ्क्षेत् विभागे साकाङ्क्षं विभागे स्यात् इति जैमिनिसूत्रेण दत्त आकाङ्क्षासहितत्वात् वाक्यत्वं सम्पद्यते। द्वयोः वस्तुनोः यदा सम्बन्धः भवति, स सम्बन्धः षष्ठीविभक्त्या तावत् उच्यते। तर्हि चैत्रस्य गृहं, चैत्रस्य भार्या, रामस्य ग्रामः इत्यादिरूपेण यत्र यत्र षष्ठीविभक्त्याः प्रयोगः भवति तत्र सम्बन्ध एव गम्यते। तस्मात् तत्र षष्ठीविभक्त्या अथवा सम्बन्धस्य न कारकत्वम् इति अवसीयते। पुनः महावाक्यविषयेपि पाणिनिना उक्तं तृतीयाध्याये यथा जैमिनिना अर्थैकत्वादेकं वाक्यं साकाङ्क्षम् इत्युक्तं, तथा अत्र पाणिनिना विभाषा साकाङ्क्षे इत्युक्तम्। अस्ति आकाङ्क्षा अस्मिन्निति साकाङ्क्षम् इति तत्र महाभाष्यं। तस्मात् तु साकाङ्क्षे नाम द्वयोः वाक्ययोः यदि आकाङ्क्षा भवति तदा लङ् वा लृड् वा प्रयोक्तुं शक्यते इति तस्य सूत्रस्य अर्थः। उदाहरणञ्च दत्तं, स्मरसि कृष्णा यत् कश्मीरेषु वत्स्यामः तत्र सक्तून् पास्यामः लृट्। स्मरसि कृष्णा यत् कश्मीरेषु अवसाम तत्र सक्तून् अपिबाम इति लङ् अपि प्रयोक्तुं शक्यते। तस्मात् पाणिनिना वर्णमारभ्य महावाक्यपर्यन्तं शब्दसंस्कारः कृतः इति निश्चय्यते। अस्तु, ततः पदमत्र द्विधा भिन्नं। पाणिनेः पूर्वं नामाख्यातोपसर्गनिपाताः इत्यादि चतुर्विधत्वं वा, कर्मप्रयोजनीयानपि सम्मेल्य पञ्चविधत्वं वा वर्तते स्म। अत्र तु पाणिनिना द्विविधमेव पदं, सुबन्तं तिङन्तं च द्वयोरपि पदत्वं वर्तते। अन्येषामपि पूर्वाचार्याणां ये वदन्ते नामाख्यात उपसर्गनिपाताः तत्सत्यानि ते सर्वेपि अत्रैव आनीय स्वबन्तेषु वा तिङन्तेषु वा निक्षिप्यन्ते। अयञ्च अत्र विशेषः। तदा किं भवति, पदस्य द्वैविध्यं वर्तते इति तत्र नीयते। पुनः महाभाष्ये ऋक्सूत्रे
पतञ्जलिना उक्तं चतुष्टयी शब्दानां प्रवृत्तिः इति। शब्दानां तावत् चत्वारि प्रवृत्तिनिमित्तानि भवन्ति। तानि कानि इति चेत् जातिशब्दानि, जातिः, गुणः, क्रिया, संज्ञा, एतेषां प्रवृत्तिनिमित्तत्वम् इत्युच्यते। तत्र व्यक्तिः वर्तते, जातिस्तु व्यक्त्या सह एव नान्तरीयकत्वात् समवायसम्बन्धात् भासते, किन्तु व्यक्तेः पृथक् जातिः द्रष्टुं दर्शयितुं वा न शक्यते। एवमेव गुणानामपि गुणानाञ्च परार्थत्वात् असम्बन्धः समत्वात् स्यादिति जैमिनिसूत्रं। गुणानामपि पारार्थ्यं वर्तते। कञ्चन गुणं कस्याश्चन व्यक्त्याः पृथक्कृत्य द्रष्टुं दर्शयितुं न शक्यते। एवमेव गुणोपि व्यक्त्या सह एव वर्तते। क्रिया नाम अत्यन्तापरदृष्टा अशक्या पिण्डीभूय निदर्शयितुं सासु अनुमानगम्या यथा गर्भः निर्लुठितः इति परोक्षे लिटिति सूत्रे पतञ्जलिः। तस्मात् क्रिया नाम फलानुमेया, साक्षात् द्रष्टुं न शक्यते न वा दर्शयितुं। तस्मात् क्रियाया अपि चैत्रः ग्रामं गच्छति इत्याद्युदाहरणेषु व्यक्त्या सहैव तत्र भासनं भवति। एवमेव संज्ञाया अपि व्यक्त्याः पृथक्कृत्य द्रष्टुं दर्शयितुं वा न शक्यते इति चतुष्टयी शब्दानां प्रवृत्तिः इत्युक्तम्। एवमेव तत्र पदानां शब्दानाम् अर्थविषये किमुक्तं, पञ्चकं प्रातिपदिकार्थः इति कुत्सिते इति सूत्रे पञ्चमाध्याये पतञ्जलिना निरूपितं। प्रातिपदिकस्य न एक एव अर्थः, किन्तु अर्थपञ्चकं भवति इति। जात्यादयः अर्थाः तत्र गौः इत्यस्य जात्यादयः अर्थाः जातिः, सम्बन्धः इत्यादयः। ततश्च य एते अत्र सिद्धान्ताः प्रतिपाद्यन्ते, अर्थात् पाणिनीये प्रतिपादिताः, ताः सिद्धान्ताः प्रायेण सर्वास्वपि भाषासु अन्वेतुं शक्यन्ते। अत्र पाणिनिना पञ्चकं प्रातिपदिकार्थः इति प्रत्यपादि। अयं विषयः, एतादृशाः विषयाः स्पष्टतया पाणिनिना नोच्यन्ते, किन्तु भाष्यकारादिभिः विव्रियन्ते। अत्र एकस्य प्रातिपदिकस्य एक एव अर्थः इति लोके जनाः मन्यन्ते, किन्तु अत्र एतत् प्रतिपाद्यते यत् एकस्य प्रातिपदिकस्य पञ्च अर्थाः सन्ति। कथं वा इति उदाहरणपूर्वकं किञ्चित् पश्यामः। गौर्नहन्तव्या इत्युक्ते गोशब्दस्य एकवचनत्वेपि जातौ एकवचनम् इत्युच्यते। सर्वा गावः अत्र अर्थः एकस्य गोशब्दस्य, अर्थात् जातिः अर्थः। न कापि गौः हन्तव्या इति अर्थः। अस्तु, तदा गामानया इत्युच्यते। आचार्यः शिष्यं ब्रूते गामानया इति। कति वा गावः आनेतव्याः इति प्रश्ने एका एव गौः आनीयते, अर्थात् व्यक्तिरेव आनीयते, न तु जातिः। तस्मात् एकत्र शब्दस्य जातिरर्थः, अन्यत्र व्यक्तिः अर्थः। पतञ्जलिना तत्र एकशेषसूत्रे तत्र पतञ्जलिना उच्यते, जातिवादिनः सन्ति, व्यक्तिवादिनः सन्ति। कस्य वादः स्वीकरणीयः इत्युक्ते, किं जातिर्वा अर्थः शब्दस्य, व्यक्तिर्वा इत्युक्ते उभयोः उभयं पदार्थः इति महाभाष्यं। विशेषस्तु अयं, कस्यचित् किञ्चित् प्रधानभूतं, गौर्नहन्तव्या इत्यत्र जातिः प्रधानं, व्यक्तिः अप्रधानं, किञ्चित् गुणभूतं। गौरानेतव्या इत्युक्ते, गामानया इत्युक्ते व्यक्तिः प्रधानं, जातिस्तु गुणीभूतः, गुणभूतो वा।
कस्मात् जातिव्यक्त्योः नान्तरीयकत्वात् समवायसम्बन्धत्वात् तस्मात् जातिः एकः अर्थः व्यक्तिः अपरः अर्थः लिङ्गमपि अर्थः गौर् नाम स्त्रीलिङ्गं जातिव्यक्तिलिङ्गसङ्ख्या एका गौः यच्चर्थः कारकं पंचमः अर्थः कारकं जातिव्यक्तिलिङ्गसङ्ख्या कारकाणि पंचकं प्रातिपदिकार्थः इति सिद्धं तत्र कारकं नाम करोति क्रियान् निर्वर्तयति इति कारकं क्रियाजनकत्वं कारकत्वम् इत्यर्थः चैत्रः किं करोति इति प्रश्नः पचति हसति पठति इत्यादिरूपेण तस्मात् चैत्रः पचति चैत्रः पठति इत्यादिरूपेण वाक्यं सम्पद्यते अर्थवदेव एवञ्च भर्तृहरिणा तत्र साधनसमुद्देशे पदकाण्डे वाक्यपदीये उच्यते स्वाश्रये समवेतानां तद्वदेव आश्रयान्तरे क्रियाणामभिनिष्पत्तौ सामर्थ्यं साधनं विदुः साधनम् अथवा कारकं नाम किं सामर्थ्यमेव सामर्थ्यं नाम शक्तिः तस्मात् तत्र कर्तरिप्रयोगः कर्मणि प्रयोगः वर्तते इति कृत्वा तत्रैव साक्षात् क्रियाजनकत्वं कारकत्वम् अन्यत्र करणकारके सम्प्रदाने अपादाने अधिकरणकारके च किं भवति तेषां साक्षात् क्रियया सम्बन्धः न भवति किन्तु कर्तृकर्मद्वारा तस्मात् स्वाश्रये समवेतानां तद्वदेव आश्रयान्तरे क्रियाणाम् अभिनिष्पत्तौ अर्थात् क्रियाजनकत्वे क्रियाजनने सामर्थ्यं या शक्तिः सा शक्तिरेव कारकशब्देन उच्यते आङ्ग्लभाषायां प्रिपोजिशन्स् इति वदन्ति अत्र तु विभक्तयः इति वदन्ति विभज्यते प्रातिपदिकार्थः अनया इति विभक्तिः अस्तु तर्हि सम्बन्धः कारकेभ्योऽन्यः तत्रैव वाक्यपदीये साधनसमुद्देशे क्रियाजनकत्वं वर्तते कर्तृकर्मादीनां कारकाणां साक्षाद्वा परम्परासम्बन्धेन वा किन्तु अत्र सम्बन्धविषये द्वयोः वस्तुनोः द्वयोर्व्यक्त्योः द्वयोर्विषययोर्वा कश्चन सम्बन्धः वर्तते तत्र क्रियाजनकत्वं नास्ति चैत्रस्य किम् इत्युक्ते चैत्रस्य पुस्तकम् इति वा चैत्रस्य भार्या इति वा चैत्रस्य गृहम् इति वा समाधानत्वेन तत्र नामैव आगच्छति न तु क्रिया तस्मात् क्रियाजनकत्वं कारकत्वम् इति उद्घोषः वर्तते षष्ठ्याः कारकत्वं नास्ति सम्बन्धस्य कारकत्वं नास्ति इति सम्बन्धम् अभिव्यनक्ति षष्ठी विभक्तिः इति नियमः तस्मात् अत्र पञ्चकं प्रातिपदिकार्थः अयं विषयः इतरास्वपि भाषासु द्रष्टुं शक्यते यद्यपि पाणिनिना संस्कृतभाषाया एव संस्कारः कृतः तथापि ऋषीणां पुनराद्यानां वाचमर्थोऽनुधावति इति भवभूतेः श्लोकं पुरस्कृत्य तेषां मुखात् तु ऋषीणां मुखात् तु पाणिन्यादीनां मुखात् तु यत्किञ्चित् बहिरागच्छति तम् अनुसृत्य अर्थः अनुधावति अस्मादृशां तु अर्थं प्रथमतः मनसि आनीय तदनन्तरं तत् सम्बद्धः शब्दः गौः पुस्तकम् इत्यादिः प्रयुज्यते एवञ्च अत्र पाणिनिना भिन्नभिन्नविषयेषु भिन्नभिन्नरीत्या तत्र सूत्राणि निर्मितानि अयञ्च अत्र विशेषः अत्र सूत्राणाम् एकत्रैव सूत्राणां सर्वेषामपि एकत्रैव भवनम् इति अर्थः स्युः सर्वाणि सूत्राणि इति नास्ति नियमः सुपोधातुप्रातिपदिकयोः इति द्वितीयाध्याये उक्तः तस्य शेषत्वेन षष्ठाध्याये अलुक् विहितः अलुगुत्तरपदे इति सूत्रेण अत्र लुक् विधीयते द्वितीये षष्ठे च अलुग् विधीयते
तस्मात् यत्र यत्र सम्बन्धः सूत्राणां भवति स सम्बन्धः आकाङ्क्षया तावत् निर्णेतव्यः, न तु पाणिनिना एवम् उक्तं तत्र उक्तम् इति न वक्तव्यं। कोत इति चेत् मीमांसायामपि पूर्वमीमांसायां शाखाधिकरणं वर्तते। शाखान्तरोक्तानामपि अङ्गानां तत्र वेदशक्तिः प्रसरति इति कृत्वा आकाङ्क्षावशात् एकवाक्यत्वं निर्णीयते। तदनुसृत्यैव पाणिनिना, पूर्वमीमांसाम् अनुसृत्यैव पाणिनिनापि परस्परसम्बद्धसूत्राणि अन्यत्र प्रदेशेषु अर्थात् अन्य अध्यायेषु उच्यन्ते। तस्मात् पाणिनेः सूत्रविधानम् अत्यन्तं किं भवति, अनुसर्तव्यं भवति। इतरेष्वपि शास्त्रेषु यत्र यत्र वाक्यार्थबोधः, स वाक्यार्थबोधः कथं वा नेतव्यः इति चेत् आकाङ्क्षा परस्पराकाङ्क्षा वर्तते वा न वा इति परिशील्य तदनन्तरं यदि एकार्थबोधकत्वं स्यात् तदैव एवं करणीयमिति षड्विधमेव सूत्रं व्याकरणे इष्यते। अन्यत्रापि शास्त्रेषु विधिशास्त्राणि सन्ति। एतावन्ति सूत्राणि न भवन्ति तत्र। प्रायेण निषेधसूत्राणि, विधिसूत्राणि सन्ति, निषेधसूत्राणि च। तस्मात् विधिनिषेधावगतहेतुर्महावाक्यं प्रबन्धः इति भोजराजः। तस्मात् इतरेषां सूत्राणाम् अत्र आवश्यकता वर्तते। अतिदेशः तत्र क्रियते। स्थानिवदादेशो नल्विधौ, अल्विधिं परित्यज्य अनेन सूत्रेण स्थानिवद्भावः, आदेशोपि स्थानिवदेव स्यात् इति स्थानिवद्भावः विधीयते। अन्यत्रापि अत्र सूत्रनिर्माणे आश्चर्यचकिता भवेम। यतो अष्टाध्यायस्य द्वितीयपादस्य प्रारम्भे एकं सूत्रं विरचितं पूर्वत्रासिद्धमिति। प्रायेण पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रं सिद्धमेव भवति, न कदाप्यसिद्धं। किन्तु पाणिनिना एतत् प्रार्थ्यते यतो मया एतादृशः नियमः, आहार्यज्ञानमित्युच्यते न तु यथार्थज्ञानम्, एतादृशः नियमः इष्यते यतो पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रम् असिद्धमेव स्यात् न तु सिद्धम् इति। उत्तरत्रापि सूत्रेषु अष्टमाध्यायस्य द्वितीयपादमारभ्य यानि सूत्राणि सन्ति तेष्वपि सूत्रेषु पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रम् असिद्धं भवत्येव इति स्वीकृतम्। एवमेव केचन विषयाः ये न स्पृष्टाः ते इतरशास्त्रेभ्यः आनीय अत्र पदानां संस्कारः करणीयः इति पाणिनिः सूचयति। अपाणिनीयशब्दानां प्रयोगविषये पाणिनिना एव अपाणिनीयः शब्दः प्रयुक्तः षष्ठाध्याये सुडागमसन्दर्भे, सुडागमविधानसन्दर्भे, यत् अपरस्पराः क्रिया सातत्ये इति। तत्र सातत्ये इति शब्दः सर्वादीनि सर्वनामानि इति सूत्रे पतञ्जलिना अयं विषयः चर्चितः। सातत्ये इति शब्दः न पाणिनीयशास्त्रारूढः किन्तु पूर्वाचार्यव्याकरणारूढः। अर्थात् पाणिनिना किं क्रियते, कञ्चन अपाणिनीयशब्दं प्रयुज्य एकत्र अनुमतिद्वारा सर्वानुमतिः भवति। अर्थात् ये शब्दाः मया अत्र न संस्कृताः अष्टाध्याय्यां, कुशोदरादीनि यथोपदिष्टम् इत्यपि वर्तते, ते शब्दाः यदि प्रयुज्यन्ते, ते शब्दाः यदि अन्यैः आचार्यैः संस्क्रियन्ते, ते अपि शब्दाः प्रमाणमेव इति अनेन निरूपितम् इति शमं भूयात्।